श्री नारद उवाच संकटनाशन गणेश स्तोत्र। प्रणम्या शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुष् कामार्थ सिद्धये आयुष् कामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशं तु गजाननम् द्वादशैतानि नामानि विसन्ध्यं यः पठेत् नरः नाच विघ्नभयं तस्य सर्वसिद्धिश्च जायते सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः लभते नात्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकटनाशन गणेश द्वादश नाम स्तोत्रं संपूर्ण।